శ్రీ నమః నమ వివర్ధన స్తోత్రం ఈ స్తోత్రాన్ని నిత్యము పఠించుట వల్ల బుద్ధి అనేటువంటిది పెంపొందుతుంది ధారణాశక్తి వృద్ధి పొందుతూ ఉంటుంది పిల్లలకు తెలివితేటలు అనేటివి పెరుగుతాయి ముఖ్యంగా ఇది విద్యార్థులకు ఎంతో ఉపయోగకరమైనటువంటి స్తోత్రం स्कन्दौ उवाच योगीश्वरो महासेनः कार्तिके योगिनन्दनः स्कन्दः कुमारसेनानीः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च शिखिध्वजः तारकारिरमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरज्जन्मागणाधीश पूर्वजो मुक्तिमार्गकृतो सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः अष्टाविंशतिनामानि मदीयानीतियः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्र कार्याविचारणा इति श्रीरुद्रयामले रुद्रयामळे प्रज्ञाविवर्धनस्तोत्रम् सम्पूर्णम् ॐ स्वस्ति